अथ सप्तषष्ठितमः सर्गः। पूर्वजोऽप्युक्तमात्रस्तु लक्ष्मणेन सुभाषितम् सारग्राही महासारम् प्रतिजग्राह राघवः। सौनिगृह्य महाबाहुः प्रवृद्धम् रोषमात्मना अवष्टभ्य धनुश्चित्रम् रामो लक्ष्मणमब्रवीत्। किं करिष्यावहे वत्स, क्व वा गच्छाव लक्ष्मण, केनोपायेन पश्यावः सीतामिह विचिन्तय। तं तथा परितापार्थम् लक्ष्मणो वाक्यमब्रवीत्, इदमेव जनस्थानम् त्वमन्वेषितुमर्हसि। राक्षसैर्बहुभीकीर्णम् नानाद्रुमलतायुतम् सन्तीह गिरिदुर्गाणि निर्दराः कन्दराणि च। गुहाश्च विविधा घोरा नानामृगगणाकुलाः आवासाः किन्नराणाम् च गन्धर्वभवनानि च। तानि युक्तो मया सार्धम् समन्वेषितुमर्हसि त्वद्विधा बुद्धिसम्पन्ना महात्मानो नरर्षभाः। आपत्सु न प्रकम्पन्ते वायुवेगैरिवाचलाः। इत्युक्तस्तद्वनम् सर्वम् विचचार स लक्ष्मणः। क्रुद्धो रामः शरम् घोरम् सन्धाय धनुषिक्षुरम् ततः पर्वतकूटाभम् महाभागम् द्विजोत्तमम्। ददर्श पतितम् भूमौ क्षतजार्द्रम् जटायुषम्। तम् दृष्ट्वा गिरिशृङ्गाभम् रामो लक्ष्मणमब्रवीत्। ददर्श पतितम् भूमौ क्षतजार्द्रम् जटायुषम्। तम् दृष्ट्वा गिरिशृङ्गाभम् रामो लक्ष्मणमब्रवीत्। अनेन सीता वैदेही भक्षिता नात्र संशयः, गृध्ररूपमिदम् व्यक्तम् रक्षो भ्रमति काननम्। भक्षयित्वा विशालाक्षी मास्ते सीताम् यथा सुखम्। एनम् वधिष्ये दीप्ताग्रैः शरैर्घोरैरजिम्मघैः। इत्युक्त्वाभ्यपतद्द्रष्टुम् सन्धाय धनुषिक्षुरम्। क्रुद्धो रामः समुद्रान्ताम् चालयन्निव मेदिनीम्। तम् दीनदीनया वाचा सफेनम् रुधिरम् वमन् अभ्यभाषत पक्षी स रामम् दशरथात्मजम्। यामोषधीमिवायुष्मन् न्वेषसि यामोषधीमिवायुष्मन्नन्वेषसि महावने, सा देवी मम च प्राणा रावणेनोभयम् हृतम्। त्वया विरहिता देवी लक्ष्मणेन च राघव, ह्रियमाणा मया दृष्टा रावणेन बलीयसा। सीतामभ्यवपन्नोऽहम् रावणश्च रणे प्रभो, विध्वंसितरथश्छत्रः पतितो धरणीतले। एतदस्य धनुर्भग्ना मेते चास्य शरास्तथा, अयमस्य रणे राम भग्नः साङ्ग्रामिको रथः। अयम् तु सारथिस्तस्य मत्पक्षनिहतो भुवि, परिश्रान्तस्य मे पक्षौ छित्त्वा खड्गेन रावणः। सीतामादाय वैदेही मुत्पपात विहायसम्,
रक्षसा निहतं पूर्वं मां न हन्तुं त्वमर्हसि। रामस्तस्य तु विज्ञाय सीतासक्तां प्रियां कथां गृध्रराजं परिष्वज्य परित्यज्य महद्धनुः। निपपातावशो भूमौ रुरोदसः लक्ष्मणः द्विगुणीकृततापार्तो रामो धीरतरोऽपि सन्। एकमेकायने कृच्छ्रे निःश्वसन्तं मुहुर्मुहुः समीक्ष्य दुःखितो रामः सौमित्रिमिदमब्रवीत्। राज्यं भ्रष्टं वने वासः सीता नष्टा मृतो द्विजः ईदृशीयं ममा लक्ष्मीर्दहेदपि हि पावकम्। सम्पूर्णमपि चेदद्य प्रतरेयं महोदधिं सोऽपि नूनं ममा लक्ष्म्या विशुष्येत् सरितां पतिः। नास्त्यभाग्यतरो लोके मत्तोऽस्मिन् सचराचरे येनेयं महती प्राप्ता मया व्यसनबागुरा। अयं पितुर्वयस्यो मे गृध्रराजो महाबलः शेते विनिहतो भूमौ मम भाग्यविपर्ययात्। इत्येवमुक्त्वा बहुशो राघवः सह लक्ष्मणः जटायुषं च पस्पर्श पितृस्नेहं निदर्शयन्। निकृत्तपक्षं रुधिरावसिक्तं तं गृध्रराजं परिगृह्य राघवः क्व मैथिली प्राणसमागतेति विमुच्य वाचं निपपात भूमौ। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे सप्तषष्ठितमः सर्गः।